नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दृष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणिधितासि भूतानामखिलेषु या भूतेषु सततं तस्मै यापि देव्ये नमो नमः। स्थितिरूपेण या कृष्णे सदयापि विस्थिता जगत् तामस्तस्यै नमस्तस्यै नमस्तस्यै नमो नमः। जतासुरे पूर्वनिभिः संग्रहा तच्चासुरेन्द्रेण दीनेषु सेविता करोतु स नः। शुभेत्वीश्वरी शुभानि भद्रानभियन्तु चावदः। या सम्भ्रामितो विद्येत्यापिते रथमाभिदिशा च सुमेन्द्रियस्ते। या च स्मृता कक्ष्येव हन्ति च सर्वपदो भक्ति विनम्रभूर्दिवः। एवं युक्तानां देवानां तत्र पार्वती तदुभययोज हनुमानवन्दनम्। सावृत्तां सुरवैभृति सूयते यत्र शरीरकोशाश्च कुमद्भावरविज्वा स्वत्तु